भिगो स्मरामि गतिमेलं सावधान समहोस्ते सावधान सावधान श्रीलक्ष्मीनारायण ध्यान सावधान श्रीकान्त भुजकुम्भ कुङ्कुमपरीरम्भो गुणानान्निधिः पूर्वाचार्य कदम्बसे विदपद श्रीपाञ्चरात्रागमः निःस्वत्सेन विभीषण प्रभृतिभिर्भक्तैः सदा सेवितः पायान्नो भगवान् पुराण पुरुषः कुर्यात् सदा मङ्गलम् మీ దగ్గర పుష్పం ఉంటుంది, దాని రేకులు తీసి స్వామి దగ్గర అమ్మ దగ్గర పాదాల దగ్గర సమర్పణ చేయండి. श्रीलक्ष्मी कमलालयाम सुमती रामाजलद्रक्षणी कल्याणी सकलेश्वरी सर्वदा भाग्यान संधारिणी शोभांगी विमलेश्वरी विमलिनी नारायणी श्री सती पायान्न भगवान् पुराण पुरुष कुर्यात् सदा मङ्गलम् गरुडाचले जनगिरो सिंहाचले मंदिरे वैकुंठे कनकाचले यदुगिरो नारायणाख्याचले लोकमहाचले जनिषदो पुण्याचलैश्वाश्रयः पायान्नो भगवान् पुराण पुरुषः कुर्यात् सदा मङ्गलम् नित्यं नित्यमहोत्सवं बहुविधम् आसञ्जमक्षोत्सवम् पायान्न भगवान् पुराण पुरुषः कुर्यात्